ओं नमो भगवते वासुदेवाय। श्रीशुक उवाच खट्वाङ्गाद्दीर्घबाहुश्च रघुस्तस्मात् पृथुश्रवाः अजस्ततो महाराजस्तस्माद्दशरथोऽभवत्। तस्यापि भगवानेश साक्षात् ब्रह्ममयो हरिः अंशांशेन चतुर्धागात् पुत्रत्वं प्रार्थितः सुरैः। रामलक्ष्मणभरतशत्रुघ्ना इति संज्ञया तस्यानुचरितं राजन् ऋषिभिस्तत्त्वदर्शिभिः। श्रुतं हि वर्णितं भूरि त्वया सीतापतेर्मुहुः। गुर्वर्थे त्यक्तराज्यो व्यचरदनुवनं पद्मपद्भ्यां प्रियायाः। पाणिस्पर्शाक्षमाभ्यां मृजितपथरुजो यो हरीन्द्रानुजाभ्यां। वैरूप्याच्छूर्पणख्याः प्रियविरहरुषारोपितभ्रो विजृम्भत्रस्ताब्धिः। बद्धसेतुः खलदवदहनः कोसलेन्द्रोऽवतान्नः। विश्वामित्राध्वरे येन मारीचाद्यानिशाचराः। पश्यतो लक्ष्मणस्यैव हता नैरृतपुङ्गवाः। यो लोकवीरसमितो धनुरैशमुग्रं सीता स्वयंवरगृहे त्रिशतोपनीतम्। आदाय बालगजलीलैवेक्षुयष्टिं सज्जीकृतं नृपविकृष्य बभञ्जमध्ये। जित्वानुरूपगुणशीलवयोङ्गरूपां सीताभिधां सृजमुरस्यभिलब्धमानां। मार्गे व्रजन् भृगुपतेर्व्यनजत्प्ररूढं दर्पं महीमकृतयस्त्रिरराजबीजा। यः सत्यपाशपरिवीतपितुर्निदेशं स्त्रैणस्य चापि शिरसा जगृहे स भार्यः। राज्यं श्रियं प्रणयिनः सुहृदो निवासं त्यक्त्वा ययौ वनमसो निवमुक्तसङ्गः। रक्षस्वसुर्व्यकृतरूपमशुद्धबुद्धेः तस्याक्षरत्रिशिरदूषणमुख्यबन्धून्। जघ्ने चतुर्दशसहस्रमपारणीयकोदण्डपाणिरटमानवुवासकृच्छ्रम्। सीताकथाश्रवणदीपितहृच्छयेन सृष्टं विलोक्य नृपते दशकन्धरेण। जघ्नेऽद्भुतैण वपुषाश्रमतोपकृष्टः मारीचमाशु विशिखेन यथा कमुग्रः। रक्षोधमेन वृकवद्विपिने समक्षं वैदेहराजदुहितर्यपयापिताय। भ्रात्रावने कृपणवत्प्रियया वियुक्तः स्त्रीसङ्गिनां गतिमिति प्रथयंश्चचार। दग्ध्वात्मकृत्य हतकृत्यमहङ्कबन्धं सख्यं विधाय कपिभिर्दजिता गतिं तैः। बुद्ध्वाथ वालिनि हते प्लवगेन्द्रसैन्यैः वेलामगात्समनुजोजभवार्चिताङ्घ्रिः। यद्रोषविभ्रमविवृत्तकटाक्षपातसम्भ्रान्तनक्रमकरोभयगीर्णघोषः सिन्धुः शिरस्यर्हणं परिगृह्य रूपी पादारविन्दमुपगम्य बभाषयेतत्। न त्वां वयं जडधियो नु विदामभूमन् कूटस्थमादिपुरुषं जगतामधीशं। यत्सत्त्वतः सुरगणारजसः प्रजेशा मन्योश्च भूतपतयः स भवान् गुणेशः। कामं प्रयाहि जहि विश्रवसोपमेहं त्रैलोक्यरावणमवाप्नुहि वीरपत्नीं। बध्नीः सेतुमिह ते यशसो विदत्यै गायन्ति दिग्विजयिनो यमुपेत्य भूपाः। बद्धो दधौ रघुपतिर्विविधाद्रिकूटैः सेतुं कपीन्द्रकरकम्पितभूरुहाङ्गैः। सुग्रीवनीलहनुमत्प्रमुखैरनेकैः लङ्कां विभीषणदृशा विशदग्रदग्धाम्।
सा वानरेन्द्रबलरुद्धविहारकोष्ठश्रीद्वारगोपुरसदोबलभीविटङ्का निर्भज्यमानधिषणध्वजहेमकुम्भशृङ्गाटका गजकुलैर्हृदि नीपघूर्णा रक्षः पतिस्तदवलोक्य निकुम्भकुम्भधूम्राक्षदुर्मुखसुरान्तनरान्तकादीन् पुत्रं प्रहस्तमतिकाय विकम्पनादीन् सर्वानुगान् समहिनो दध कुम्भकर्णम् ताञ्यातुधानपृतनामसि शूलचापप्रासर्ष्टिशक्तिशरतोमरखड्गदुर्गाम् सुग्रीवलक्ष्मणमरुत्सुतगन्धमादनीलाङ्गदर्क्षपनसादिभिरन्वितोगात् तेनेकपारघुपतेरभिपत्य सर्वे द्वन्द्वं वरोथमिभपत्तिरथाश्वयोधैः जघ्नुर्द्रुमैर्गिरिगदेषुभिरङ्गदाद्याः सीताभिमर्शहतमङ्गलरावणेशान् रक्षः पतिस्वबलनष्टिमवेक्ष्य रुष्ट आरुह्य यानकमथाभिससार रामम् स्वस्यन्दने द्युमतिमातलिनोपनीते बिभ्राजमानमहनन्निशितैः क्षुरप्रैः रामस्तमाह पुरुषादपुरीशयन्नः कान्तासमक्षमसतापहृताश्वपत्ते त्यक्तत्रपस्य फलमस्य जुगुप्सितस्य यच्छामि काल इव कर्तुरलङ्घ्यवीर्यः एवं क्षिपन्धनुषि सन्धितमुत्ससर्ज बाणं स वज्रमिव तद्धृदयं बिभेद सोऽसृग्वमन्दशमुखैर्न्यपतद्विमानात् हाहेति जल्पति जने सुकृतीव रिक्तः ततो निष्क्रम्य लङ्कायायातु धान्यः सहस्रतः मन्दोदर्या समन्दस्मिन् प्ररुदत्य उपाद्रवन् स्वान् स्वान् बन्धून् परिष्वज्य लक्ष्मणेषुभिरर्दितान् रुरुदुः सुस्वरन् दीनाघ्नन्त्य आत्मानमात्मना हाहतास्म वयन्नाथ लोकरावण रावण कंयायाच्छरणं लङ्का त्वद्विहीना परार्दिता नैवं वेद महाभाग भवान् कामवशङ्गतः तेजोनुभावं सीताया येन नीतो दशामि मां कृतैषा विधवा लङ्का वयं च कुलनन्दन देहकृतोन्नं गृध्राणामात्मा नरकहेतवे श्रीशुक उवाच स्वानां विभीषणश्चक्रे कोसलेन्द्रानुमोदितः पितृमेधविधानेन यदुक्तं साम्परायिकं ततो ददर्श भगवानशोकवनिकाश्रमे क्षामां स्वविरहव्याधिं शिंशपामूलमास्थितां रामः प्रियतमां भार्यां दीनां वीक्ष्यान्वकम्पत आत्मसन्दर्शनाह्लादविकसन्मुखपङ्कजा आरोप्यारुरुहेयानं भ्रातृभ्यां हनुमुद्यतः विभीषणाय भगवान् दत्त्वा रक्षो गणेशताम् लङ्कामायुश्च कल्पान्तं ययौ चीर्णव्रतः पुरीम् अवकीर्यमाणः कुसुमैर्लोकपालार्पितैः पथि उपगीयमानचरितः शतधृत्यादिभिर्मुदा गोमूत्रयावकं श्रुत्वा भ्रातरं वल्कलाम्बरं महाकारुणिकोतप्यज्जटिलं स्थण्डिलेशयं भरतप्राप्तमाकर्ण्य पौरामात्यपुरोहितैः पादुके शिरसिन्यस्य रामं प्रत्युद्यतोऽग्रजं नन्दिग्रामात् स्वशिबिरात् गीतभादित्रनिस्वनैः ब्रह्मघोषेण च मुहुः पठद्भिर्ब्रह्मवादिभिः स्वर्णकक्षपताकाभिर्हैमैश्चित्रध्वजैरथैः सदश्वैरुक्मसन्नाहैर्भटैः पुरटवर्मभिः श्रेणीभिर्वारमुख्याभिर्भृत्यैश्चैव पदानुगैः पारमेष्ठ्यान्युपादाय पण्यान्युच्चावचानि च पादयोर्न्यपतत्प्रेम्णा प्रक्लिन्न हृदये क्षणः
पादुकेऽन्यस्य पुरतः प्राञ्जलिर्बाष्पलोचनः तमाश्लिष्य चिरन्दोर्भ्यां स्नापयन्नेत्रजैर्जलैः रामो लक्ष्मणसीताभ्यां विप्रेभ्यो येर्ह्यसत्तमाः तेभ्यः स्वयं नमश्चक्रे प्रजाभिश्च नमस्कृतः धुन्वन्त उत्तरासङ्गान् पतिं वीक्ष्य चिरागतम् उत्तराः कोसलामाल्यैः किरन्तो न नृतुर्मुदा पादुके भरतो गृह्णाच्चामरव्यजनोत्तमे विभीषणः स सुग्रीवश्वेतच्छत्रं मरुत्सुतः धनुर्निषङ्गाञ्छत्रुघ्नः सीतातीर्थकमण्डलम् अबिभ्रदङ्गदः खड्गं हैमं चर्मर्क्षरान् नृप पुष्पकस्थोन्वितस्त्रीभिस्तूयमानश्च वन्दिभिः विरेजे भगवान् राजन् ग्रहैश्चन्द्र इवोदितः भ्रातृभिर्नन्दितः सोऽपि सोत्सवां प्राविशत्पुरीं प्रविश्य राजभवनं गुरुपत्नी स्वमातरं गुरून् वयस्यावरजान् पूजितः प्रत्यपूजयत् वैदेही लक्ष्मणश्चैव यथावत् समुपेयतुः पुत्रान् स्वमातरस्तास्तु प्राणांस्तन्वयवोत्थिताः आरोप्याङ्केऽभिषिञ्चन्तो बाष्पौघैर्विजहुःशुचः जटानिर्मुच्य विधिवत्कुलवृद्धैः समङ्गुरुः अभ्यषिञ्चद्यथैवेन्द्रं चतुःसिन्धुजलादिभिः एवं कृतशिरस्नानः सुवासास्रग्व्यलङ्कृतः स्वलङ्कृतैः सुवासोभिर्भ्रातृभिर्भार्यया बभौ अग्रहीदासनं भ्रात्रा प्रणिपत्यप्रसादितः प्रजास्वधर्मनिरता वर्णाश्रमगुणान्विताः जुगोपपितृवद्रामो मेनिरे पितरं च तम् त्रेतायां वर्तमानायां कालः कृतसमोऽभवत् रामे राजनिधर्मज्ञे सर्वभूतसुखावहे वनानि नद्यो गिरयो वर्षाणि द्वीपसिन्धवः सर्वे कामदुःखा आसन् प्रजानां भरतऋषभ नाधिव्याधिजराग्लानि दुःखशोकभयक्लमाः मृत्युश्चानिच्छतां नासीद्रामे राजन्यधोक्षजे एकपत्नी व्रतधरो राजऋषिचरितः शुचिः स्वधर्मं गृहमेधीयं शिक्षयन् स्वयमाचरत् प्रेम्णानुवृत्त्याशीलेन प्रश्रजावनता सती धिया ह्रिया च भावज्ञा भर्तुः सीता हरन्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे रामचरिते दशमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द